ॐ श्री गणेशाय नमः। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवी मुपहव्ये श्रीर्मा देवी जुषताम्। कामसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्ये श्रियं। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनिमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्ववृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो या अन्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। शुप्तिपाशामलां ज्येष्ठाम् अलक्ष्मीं नाश्याम्यहम्। अभूतेम समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारा दुराधर्षां नित्यपुष्टाङ्करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहव्ये श्रियं। मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रियतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्कलीतवस मे गृहे नीच देवीं मातरां श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देऽहं पुरुषानहम्। यः शुचि प्रियतो भूत्वा जुहुयादाजमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। इति ऋग्वेदोक्तं श्रीसूक्तम्। ॐ श्री गणेशाय नमः। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवी मुपहव्ये श्रीर्मा देवी जुषताम्। कामसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्ये श्रियं। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनिमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्ववृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो या अन्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। शुप्तिपाशामलां ज्येष्ठाम् अलक्ष्मीं नाश्याम्यहम्। अभूतेम समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारा दुराधर्षां नित्यपुष्टाङ्करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहव्ये श्रियं। मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रियतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्कलीतवस मे गृहे नीच देवीं मातरां श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् पुरुषानहं यः शुचि प्रियतो भूत्वा जुहुयादाजमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् इति ऋग्वेदोक्तं श्रीसूक्तम्।